यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै
स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम्
यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै
स्तोत्रे जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम्
यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः
स्तोत्रे जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम्
यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै
स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रे जगत्त्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम्
यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुत्पूतबुद्धिपटुभिः सुरलोकनाथै
स्तोत्रे जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्तत्रितयचित्तहरे रुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम्